हिरण्यवर्णाः शुचयः पावकायासु जातः कश्यपो यास्विन्द्रः। अग्नीया गर्भं दधिरे विरूपास्तान आपश्यग्स्यो नाभवन्तु। यासागं राजा वरुणो याति मध्ये सत्यानृते अवपश्यन् जनानाम्। मधुश्च्युतः शुचयो याः पावकास्तान आपश्यग्स्यो नाभवन्तु। यासा आं देवादिवि कृण्वन्ति भक्ष्यं या अन्तरिक्षे बहुधा भवन्ति। याः पृथिवीं पयसोन्दन्ति शुक्रास्तान आपश्यग्स्यो नाभवन्तु। शिवेन मा चक्षुषा पश्यतापः शिवया तनुवोपस्पृशतत्त्वचं मे। सर्वागुम् अग्नीगुम् रप्सुषदो हुवे वो मयि वर्चो बलमोजो निधत्ता। पवमानः सुवर्जनः पवित्रेण विचर्षणिः। यः पोता स पुनातु मा। पुनन्तु मा देव जनाः। पुनन्तु मनवो धिया। पुनन्तु विश्व आयवः। जातवेदः पवित्रवत्। पवित्रेण पुनाहि मा। शुक्रेण देवदीप्यत। अग्ने क्रत्वा क्रतुगुम्रनु। यत्ते पवित्रमर्चिषि। अग्ने विततमन्तरा। ब्रह्मतेन पुनीमहे। उभाभ्यां देवसवितः। पवित्रेण सवेन च। इदं ब्रह्म पुनीमहे। वैश्वदेवी पुनति देव्यागात्। यस्यै बह्वीस्तनुवो वीतपृष्ठाः। तया मदन्तः सदमाद्येषु। वयग्स्याम पतयोरयीणाम्। वैश्वानरो रश्मिभिर्मा पुनातु। वातः प्राणेने शिरोमयो भूः। ध्यावा पृथिवी पयसा पयोभिः। रतावरी यज्ञिये मा पुनीताम्। बृहद्भिः सवितस्त्रभिः। वर्षिष्ठैर्देवमन्मभिः। अग्ने दक्षैः पुनाहि मा। येन देवा अपुनता। येनापो दिव्यङ्कषः। तेन दिव्येन ब्रह्मणा। इदं ब्रह्म पुनीमहे। यः पावमानीरत्येति। ऋषिभिः संवृतगुं रसम्। सर्वगुं सपूतमश्नाति। स्वदितं मातरिश्वना। पावमानीर्यो अध्येति। ऋषिभिः संवृतगुं रसम्। तस्मै सरस्वती दुहे। क्षीरगं सर्पिर्मधोदकम्। पावमानी स्वस्त्ययनीः सुदुगाहि पयस्वतीः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगुं हितम्। पावमानीर्दिशन्तु नः इमं लोकमतो अमुम् कामान् समर्थयन्तु नः देवीर्दैवैः समावृताः। पावमानी स्वस्त्ययनीः सुदुघाहि कृतश्च्युतः ऋषिभिः सम्रतो रसः ब्राह्मणेष्वमृतगुं हितम्। येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा। प्राजापत्यं पवित्रम् शतोऽध्यामगुं हिरण्मयम् तेन ब्रह्मविदो वयम् पूतं ब्रह्म पुनीमहे। इन्द्रः सुनीति सह मा पुनातु सोमस्वस्त्या वरुणः समीक्षाः। यमो राजा प्रमृणाभिः पुनातु मा। जातवेदामूर्जयन्त्या पुनातु भूर्भुवः सुवः। तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये। दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः। ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शं चतुष्पदे। ॐ शान्ति शान्ति शान्तिः। हिरण्यवर्णाः शुचयः पावकायासु जातः कश्यपो यास्विन्द्रः। अग्नीया गर्भं दधिरे विरूपास्तान आपश्यग्स्यो नाभवन्तु। यासागं राजा वरुणो याति मध्ये सत्यानृते अवपश्यन् जनानाम्। मधुश्च्युतः शुचयो याः पावकास्तान आपश्यग्स्यो नाभवन्तु। यासा आं देवादिवि कृण्वन्ति भक्ष्यं या अन्तरिक्षे बहुधा भवन्ति। याः पृथिवीं पयसोन्दन्ति शुक्रास्तान आपश्यग्स्यो नाभवन्तु। शिवेन मा चक्षुषा पश्यतापः शिवया तनुवोपस्पृशतत्वचं मे। सर्वागुम् अग्निगुम् रप्सुषदो हुवे वो मयि वर्चो बलमोजो निधत्ता। पवमानः सुवर्जनः पवित्रेण विचर्षणिः। यः पोता स पुनातु मा पुनन्तु मा देवजनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः। जातवेदः पवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवदीत्यत्। अग्ने क्रत्वा क्रतुगुम्रनु यत्ते पवित्रमर्चिषि। अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे। उभाभ्यां देवसवितः पवित्रेण सवेन च। इदं ब्रह्म पुनीमहे। वैश्वदेवी पुनति देव्यागात्। यस्यै बह्वीस्तनुवो वीतपृष्ठाः तया मदन्तः सदमाद्येषु। वयज्ञस्याम पतयोरयीणाम्। वैश्वानरो रश्मिभिर्मा पुनातु। वातः प्राणेने शिरोमयो भूः। ध्यावा पृथिवी पयसा पयोभिः। रतावरी यज्ञिये मा पुनीताम्। बृहद्भिः सवितस्त्रिभिः वर्षिष्ठैर्देवमन्मभिः। अग्ने दक्षैः पुनाहि मा येन देवा अपुनता। येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा। इदं ब्रह्म पुनीमहे। यः पावमानीरत्येति ऋषिभिः संवृतगुं रसम्। सर्वगुं सपूतमश्नाति। स्वदितं मातरिश्वना। पावमानीर्यो अध्येति ऋषिभिः संवृतगुं रसम्। तस्मै सरस्वती दुहे। क्षीरगुं सर्पिर्मधोदकम्। पावमानी स्वस्त्ययनीः सुदुगाहि पयस्वतीः। ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतगुं हितम्। पावमानीर्दिशन्तु नः। इमं लोकमतो अमुम् कामान् समर्धयन्तु नः। देवीर्दैवैः समावृताः। पावमानी स्वस्त्ययनीः सुदुघाहि कृतश्च्युतः। ऋषिभिः संवृतो रसः ब्राह्मणेष्वमृतगुं हितम्। येन देवाः पवित्रेण आत्मानं पुनते सदा। तेन सहस्रधारेण पावमान्यः पुनन्तु मा। प्राजापत्यं पवित्रम् शतोऽध्यामगुं हिरण्मयम् तेन ब्रह्मविदो वयम् पूतं ब्रह्म पुनीमहे। इन्द्रः सुनीति सह मा पुनातु सोमस्वस्त्या वरुणः समीक्षाः। यमो राजा प्रमृणाविः पुनातु मा। जातवेदामूर्जयन्त्या पुनातु भूर्भुवः सुवः। तच्चंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये। दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः। ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शं चतुष्पदे। ॐ शान्ति शान्ति शान्तिः। हिरण्यवर्णाः शुचयः पावकायासु जातः कश्यपो यास्विन्द्रः। अग्नीया गर्भं दधिरे विरूपास्तान आपश्यग्स्यो नाभवन्तु। या सागं राजा वरुणो याति मध्ये सत्यानृते अवपश्यन् जनानाम्। मधुश्च्युतः शुचयो याः पावकास्तान आपश्यग्स्यो नाभवन्तु। या सा आं देवा दिवि कृण्वन्ति भक्ष्यं या अन्तरिक्षे बहुधा भवन्ति। याः पृथिवीं पयसोन्दन्ति शुक्रास्तान आपश्यग्स्यो नाभवन्तु। शिवेन मा चक्षुषा पश्यतापः शिवया तनुवोपस्पृशतत्त्वचं मे। सर्वागुम् अग्निगुं रप्सुषदो हुवे वो मयि वर्चो बलमोजो निधत्ता। पवमानः सुवर्जनः पवित्रेण विचर्षणिः। यः पोता स पुनातु मा। पुनन्तु मा देवजनाः पुनन्तु मनवो धिया। पुनन्तु विश्व आयवः। जातवेदः पवित्रवत् पवित्रेण पुनाहि मा। शुक्रेण देवदीत्यत् अग्ने क्रत्वा क्रतुगुम्रनु। यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा। ब्रह्म तेन पुनीमहे। उभाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे। वैश्वदेवी पुनति देव्यागात् यस्यै बह्वीस्तनुवो वीतपृष्ठाः तया मदन्तः सदमात्येषु वयज्ञस्याम पतयोरयीणाम्। वैश्वानरो रश्मिभिर्मा पुनातु वातः प्राणेने शिरोमयो भूः। ध्यावा पृथिवी पयसा पयोभिः रतावरी यज्ञिये मा पुनीताम्। बृहद्भिः सवितस्त्रिभिः वर्षिष्ठैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनता येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे। यः पावमानीरत्येति ऋषिभिः संवृतगुं रसम् सर्वगुं सपूतमश्नाति स्वदितं मातरिश्वना। पावमानीर्यो अध्येति ऋषिभिः संवृतगुं रसम् तस्मै सरस्वती दुहे। क्षीरगुं सर्पिर्मधोदकम् पावमानी स्वस्त्ययनीः सुदुगाहि पयस्वतीः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतगुं हितम् पावमानीर्दिशन्तु नः। इमं लोकमतो अमुम् कामान् समर्थयन्तु नः। देवीर्दैवैः समावृताः पावमानी स्वस्त्ययनीः सुदुघाहि कृतश्च्युतः ऋषिभिः संवृतो रसः ब्राह्मणेष्वमृतगुं हितम् येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा। प्राजापत्यं पवित्रम् शतोऽध्यामगुं हिरण्मयम् तेन ब्रह्मविदो वयम् पूतं ब्रह्म पुनीमहे। इन्द्रः सुनीति सह मा पुनातु सोमस्वस्त्या वरुणः समीक्षाः यमो राजा आप्रमृणाभिः पुनातु मा। जातवेदामूर्जयन्त्या पुनातु भूर्भुवः सुवः तच्चंयोरावृणीमहे। गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः। स्वस्तिर्मानुषेभ्यः। ऊर्ध्वं जिगातु भेषजम्। शन्नो अस्तु द्विपदे। शं चतुष्पदे। ॐ शान्ति शान्ति शान्तिः। हिरण्यवर्णाः शुचयः पावकायासु जातः कश्यपो यास्विन्द्रः। अग्नीया गर्भं दधिरे विरूपास्तान आपश्यग्स्यो नाभवन्तु। यासागं राजा वरुणो याति मध्ये सत्यानृते अवपश्यन् जनानाम्। मधुश्च्युतः शुचयो याः पावकास्तान आपश्यग्स्यो नाभवन्तु। यासा आं देवादिवि कृण्वन्ति भक्ष्यं या अन्तरिक्षे बहुधा भवन्ति। याः पृथिवीं पयसोन्दन्ति शुक्रास्तान आपश्यग्स्यो नाभवन्तु। शिवेन मा चक्षुषा पश्यतापः शिवया तनुवोपस्पृशतत्वचं मे। सर्वागुम् अग्नीगुम् रप्सुषदो हुवे वो मयि वर्चो बलमोजो निधत्ता। पवमानः सुवर्जनः पवित्रेण विचर्षणिः। यः पोता स पुनातु मा। पुनन्तु मा देवजनाः। पुनन्तु मनवो धिया। पुनन्तु विश्व आयवः। जातवेदः पवित्रवत्। पवित्रेण पुनाहि मा। शुक्रेण देवदीत्यत्। अग्ने क्रत्वा क्रतुगुम्रनु। यत्ते पवित्रमर्चिषि। अग्ने विततमन्तरा। ब्रह्मतेन पुनीमहे। उभाभ्यां देवसवितः। पवित्रेण सवेन च। इदं ब्रह्म पुनीमहे। वैश्वदेवी पुनति देव्यागात्। यस्यै बह्वीस्तनुवो वीतपृष्ठाः। तया मदन्तः सदमाद्येषु। वयज्ञस्याम पतयोरयीणाम्। वैश्वानरो रश्मिभिर्मा पुनातु। वातः प्राणेने शिरोमयो भूः। ध्यावा पृथिवी पयसा पयोभिः। रतावरी यज्ञिये मा पुनीताम्। बृहद्भिः सवितस्त्रभिः। वरशिष्ठैर्देवमन्मभिः। अग्ने दक्षैः पुनाहिमा येन देवा अपुनता येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे। यः पावमानीरत्येति ऋषिभिः संवृतगुं रसम् सर्वगुं सपूतमश्नाति स्वदितं मातरिश्वना। पावमानीर्यो अध्येति ऋषिभिः संवृतगुं रसम् तस्मै सरस्वती दुहे। क्षीरगुं सर्पिर्मधोदकम् पावमानी स्वस्त्ययनीः सुदुगाहि पयस्वतीः। ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतगुं हितम् पावमानीर्दिशन्तु नः। इमं लोकमतो अमुम् कामान् समर्थयन्तु नः। देवीर्दैवैः समावृताः पावमानी स्वस्त्ययनीः सुदुघाहि कृतश्च्युतः। ऋषिभिः संवृतो रसः ब्राह्मणेष्वमृतगुं हितम् येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा। प्राजापत्यं पवित्रम् शतोऽध्यामगुं हिरण्मयम् तेन ब्रह्मविदो वयम् पूतं ब्रह्म पुनीमहे। इन्द्रः सुनीति सह मा पुनातु सोमस्वस्त्या वरुणः समीक्षाः। यमो राजा आप्रमृणाभिः पुनातु मा। जातवेदामूर्जयन्त्या पुनातु भूर्भुवः सुवः। तच्चंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये। दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः। ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शं चतुष्पदे। ॐ शान्ति शान्ति शान्तिः। हिरण्यवर्णाः शुचयः पावकायासु जातः कश्यपो यास्विन्द्रः। अग्नीया गर्भं दधिरे विरूपास्तान आपश्यग्स्योना भवन्तु। या सागं राजा वरुणो याति मध्ये सत्यानृते अवपश्यन् जनानाम्। मधुश्च्युतशुचयो याः पावकास्तान आपश्यग्स्योना भवन्तु। या सा आं देवादिवि कृण्वन्ति भक्ष्यं या अन्तरिक्षे बहुधा भवन्ति। याः पृथिवीं पयसोन्दन्ति शुक्रास्तान आपश्यग्स्योना भवन्तु। शिवेन मा चक्षुषा पश्यतापः शिवया तनुवोपस्पृशतत्वचं मे। सर्वागुम् अग्नीगुम् रप्सुषदो हुवे वो मयि वर्चो बलमोजो निधत्ता। पवमानः सुवर्जनः पवित्रेण विचर्षणिः। यः पोता स पुनातु मा। पुनन्तु मा देवजनाः। पुनन्तु मनवो धिया। पुनन्तु विश्व आयवः। जातवेदः पवित्रवत् पवित्रेण पुनाहि मा। शुक्रेण देवदीत्यत् अग्ने क्रत्वा क्रतुगुम्रनु। यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा। ब्रह्मतेन पुनीमहे। उभाभ्यां देवसवितः पवित्रेण सवेन च। इदं ब्रह्म पुनीमहे। वैश्वदेवी पुनति देव्यागात्। यस्यै बह्वीस्तनुवो वीतपृष्ठाः। तया मदन्तः सदमाद्येषु। वयग्स्याम पतयोरयीणाम्। वैश्वानरो रश्मिभिर्मा पुनातु। वातः प्राणेने शिरोमयो भूः। ध्यावा पृथिवी पयसा पयोभिः। रतावरी यज्ञिये मा पुनीताम्। बृहद्भिः सवितस्त्रभिः। वरशिष्ठैर्देवमन्मभिः। अग्ने दक्षैः पुनाहि मा। येन देवा अपुनता। येनापो दिव्यङ्कषः। तेन दिव्येन ब्रह्मणा। इदं ब्रह्म पुनीमहे। यः पावमानीरत्येति। ऋषिभिः संवृतगुं रसम्। सर्वगुं सपूतमश्नाति। स्वदितं मातरिश्वना। पावमानीर्यो अध्येति। ऋषिभिः संवृतगुं रसम्। तस्मै सरस्वती दुहे। क्षीरगुं सर्पिर्मधोदकम्। पावमानी स्वस्त्ययनीः। सुदुगाहि पयस्वतीः। ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगुंहितम् पावमानीर्दिशन्तु नः। इमं लोकमतो अमुम् कामान् समर्धयन्तु नः। देवीर्दैवैः समावृताः पावमानी स्वस्त्ययनीः सुदुघाहि कृतश्च्युतः ऋषिभिः सम्मृतो रसः ब्राह्मणेष्वमृतगुंहितम् येन देवाः पवित्रेण आत्मानं पुनते सदा। तेन सहस्रधारेण पावमान्यः पुनन्तु मा। प्राजापत्यं पवित्रम् शतोऽध्यामगुं हिरण्मयम् तेन ब्रह्मविदो वयम् पूतं ब्रह्म पुनीमहे। इन्द्रः सुनीति सह मा पुनातु सोमस्वस्त्या वरुणः समीक्षाः। यमो राजा प्रमृणाभिः पुनातु मा। जातवेदामूर्जयन्त्या पुनातु भूर्भुवः सुवः। तच्चंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये। दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः। ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शं चतुष्पदे। ॐ शान्ति शान्ति शान्तिः। हिरण्यवर्णाः शुचयः पावकायासु जातः कश्यपो यास्विन्द्रः। अग्नीया गर्भं दधिरे विरूपास्तान आपश्यग्स्यो नाभवन्तु। या सागं राजा वरुणो याति मध्ये सत्यानृते अवपश्यन् जनानाम्। मधुश्च्युतः शुचयो याः पावकास्तान आपश्यग्स्यो नाभवन्तु। या सा आं देवादिवि कृण्वन्ति भक्ष्यं या अन्तरिक्षे बहुधा भवन्ति। याः पृथिवीं पयसोन्दन्ति शुक्रास्तान आपश्यग्स्यो नाभवन्तु। शिवेन मा चक्षुषा पश्यतापः शिवया तनुवोपस्पृशतत्वचं मे। सर्वागुम् अग्निगं रप्सुषदो हुवे वो मयि वर्चो बलमोजो निधत्ता। पवमानः सुवर्जनः पवित्रेण विचर्षणिः। यः पोता स पुनातु मा पुनन्तु मा देवजनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः। जातवेदः पवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवदीत्यत्। अग्ने क्रत्वा क्रतुगुम्रनु यत्ते पवित्रमर्चिषि। अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे। उभाभ्यां देवसवितः पवित्रेण सवेन च। इदं ब्रह्म पुनीमहे। वैश्वदेवी पुनति देव्यागात्। यस्यै बह्वीस्तनुवो वीतपृष्ठाः तया मदन्तः सदमाद्येषु। वयज्ञस्यामपतयोरयीणाम् वैश्वानरो रश्मिभिर्मा पुनातु। वातः प्राणेने शिरोमयो भूः। ध्यावा पृथिवी पयसा पयोभिः। रतावरी यज्ञिये मा पुनीताम्। बृहद्भिः सवितस्त्रभिः वरशिष्ठैर्देवमन्मभिः। अग्ने दक्षैः पुनाहि मा येन देवा अपुनता। येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा। इदं ब्रह्म पुनीमहे। यः पावमानीरत्येति ऋषिभिः संवृतगुं रसम्। सर्वगुं सपूतमश्नाति स्वदितं मातरिष्वना। पावमानीर्यो अध्येति ऋषिभिः संवृतगुं रसम्। तस्मै सरस्वती दुहे। क्षीरगुं सर्पिर्मधोदकम्। पावमानी स्वस्त्ययनीः सुदुगाहि पयस्वतीः। ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतगुं हितम्। पावमानीर्दिशन्तु नः। इमं लोकमतो अमुम् कामान् समर्धयन्तु नः। देवीर्दैवैः समावृताः। पावमानी स्वस्त्ययनीः सुदुघाहि कृतश्च्युतः। ऋषिभिः संवृतो रसः ब्राह्मणेष्वमृतगुं हितम्। येन देवाः पवित्रेण आत्मानं पुनते सदा। तेन सहस्रधारेण पावमान्यः पुनन्तु मा। प्राजापत्यं पवित्रम्। शतोऽध्यामगुं हिरण्मयम् तेन ब्रह्मविदो वयम् पूतं ब्रह्म पुनीमहे। इन्द्रः सुनीति सह मा पुनातु सोमस्वस्त्या वरुणः समीक्षाः। यमो राजा आप्रमृणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातु भूर्भुवः सुवः। तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये। दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः। ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शं चतुष्पदे। ॐ शान्ति शान्ति शान्ति।